शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथ श्री विष्णु अपरनाम वासुदेव सहस्रनाम स्तोत्रम्। पद्मपुराणे उत्तरखंडे वासुदेव सहस्रनाम स्तोत्रम्। नारद पांचरात्रे विष्णु सहस्रनामं च ब्रह्म नारद पार्वती शिव संवादात्मकं विनियोगः। ओम अस्य श्री विष्णोर्नाम सहस्रस्तोत्रस्य श्री महादेव ऋषिः अनुष्टुप् छन्दः। श्री विष्णुः परमात्मा देवता। ह्रीं बीजं श्रीं शक्तिः क्लीं कीलकं चतुर्वर्ग धर्मार्थ काम मोक्ष प्राप्त्यर्थे नाम पारायणे विनियोगः। ओम वासुदेवाय विद्महे महाहंसाय धीमहि तन्नो विष्णुः प्रचोदयात्। अथ करन्यासः। श्री वासुदेवः परं ब्रह्मेत्यंगुष्ठाभ्यां नमः। मूल प्रकृतिरिति तर्जनीभ्यां नमः। महावराह इति मध्यमाभ्यां नमः। सूर्यवंशध्वज इति अनामिकाभ्यां नमः। ब्रह्मादिकाम्यललित जगदाश्चर्यशैशव इति कनिष्ठिकाभ्यां नमः। यथार्थखण्डिताशेष इति करतलकरपृष्ठाभ्यां नमः। अथ हृदयादिन्यासः। श्री वासुदेवः परं ब्रह्मेति हृदयं मूलप्रकृतिरिति शिरः महावराह इति शिखा सूर्यवंशध्वज इति कवचं ब्रह्मादिकाम्यललित जगदाश्चर्यशैशव इति नेत्रम् पार्थार्थखण्डिताशेष इति अस्त्रम्। नमो नारायणायेति न्यासं सर्वत्र कारयेत्। ओम नमो नारायणायेति दिग्बन्धः। ध्यानम्। ओम नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि। विशुद्धशुद्धसत्त्वाय महाहंसाय धीमहि तन्नो देवः प्रचोदयात्। लमित्यादि पंचपूजा। ओम नमो नारायणाय इति। ओम ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः क्लीं कृष्णाय विष्णवे विद्महे ह्रीं रामाय धीमहि तन्नो देवः प्रचोदयात्। ओम क्षरौं शं नृसिंहाय विद्महे श्रीं श्रीकंठाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम वासुदेवाय विद्महे देवकीसुताय धीमहि तन्नः कृष्णः प्रचोदयात्। ओम ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमः स्वाहा।
इति मन्त्रं समुच्चार्य यजेद्वा विष्णुमव्ययम् इति वा मन्त्रं यथोचितं जप्त्वा ध्यायेत् ध्यानम् विष्णुं भास्वत्किरीटाङ्गदबलयगणाकल्पहारोदराङ्घ्रिम् श्रीभूषं श्रीसुवक्षो मणिमकरमहाकुण्डलैर्मण्डिताङ्गम् हस्तोद्यच्चक्रशङ्खाम्बुजगलममलं पीतकौशेयवासम् विद्योतद्भासमुद्यद्दिनकरसदृशं पद्मसंस्थं नमामि। ॐ वासुदेवः परं ब्रह्म परमात्मा परात्परः परं धाम परं ज्योतिः परं तत्त्वं परं पदम् परं शिवः परो ध्येयः परं ज्ञानं परागतिः परमार्थः परं श्रेयः परानन्दः परोदयः परोऽव्यक्तात् परं व्योम परमर्धिः परेश्वरः निरामयो निर्विकारो निर्विकल्पो निराश्रयः निरञ्जनो निरातङ्को निर्लेपो निरवग्रहः निर्गुणो निष्कलोऽनन्तो भयोचिन्त्यो बलोचितः अतीन्द्रियो मितोपारो नीशो नीहोऽव्ययोक्षयः सर्वज्ञः सर्वगः सर्वः सर्वदः सर्वभावनः सर्वशास्ता सर्वसाक्षी पूज्यः सर्वस्य सर्वदृक् सर्वशक्तिः सर्वसारः सर्वात्मा सर्वतोमुखः सर्ववासः सर्वरूपः सर्वादिः सर्वदुःखः सर्वार्थः सर्वतो भद्रः सर्वकारणकारणम् सर्वातिशायितः सर्वाध्यक्षः सर्वसुरेश्वरः षड्विंशको महाविष्णुर्महागुह्यो महाविभुः नित्योदितो नित्ययुक्तो नित्यानन्दः सनातनः मायापतिर्योगपतिः कैवल्यपतिरात्मभूः जन्ममृत्युजरातीतः कालातीतो भवातिगः पूर्णः सत्यः शुद्धबुद्धस्वरूपो नित्यचिन्मयः योगिप्रियो योगमयो भवबन्धैकमोचकः पुराणपुरुषः प्रत्यक्चैतन्यः पुरुषोत्तमः वेदान्तवेद्यो दुर्ज्ञेयस्तापत्रयविवर्जितः ब्रह्मविद्याश्रयो नाद्यः स्वप्रकाशः स्वयं प्रभुः सर्वोपेय उदासीनः प्रणवः सर्वतः समः सर्वानवद्यो दुष्प्राप्यस्तुरीयस्तमसः परः कूटस्थः सर्वसंश्लिष्टो वाङ्मनोगोचरातिगः संकर्षणः सर्वहरः कालः
सर्वभयङ्करः अनुल्लङ्घ्यश्चित्रगतिर्महारुद्रो दुरासदः मूलप्रकृतिरानन्दः प्रद्युम्नो विश्वमोहनः महामायो विश्वबीजं पराशक्ति सुखैकभूः सर्वकाम्योऽनन्तलीलः सर्वभूतभशङ्करः अनिरुद्धः सर्वजीवो ऋषिकेशो मनः पतिः निरुपाधिप्रियो हंसोऽक्षरः सर्वनियोजकः ब्रह्मप्राणेश्वरः सर्वभूतभृद्देहनायकः क्षेत्रज्ञः प्रकृतिस्वामी पुरुषो विश्वसूत्रधृक् अन्तर्यामी त्रिधामान्तः साक्षी त्रिगुण ईश्वरः योगिगम्यः पद्मनाभः शेषशायी श्रियः पतिः श्रीसदोपास्य पादाब्जो नित्यश्रीः श्रीनिकेतनः नित्यवक्षः स्थलस्थश्रीः श्रीनिधिः श्रीधरो हरिः वश्यश्रीर्निश्चलश्रीदो विष्णुः क्षीराब्धिमन्दिरः कौस्तुभोद्भासितो रस्को माधवो जगदार्तिः श्रीवत्सवक्षा निस्सीमकल्याणगुणभाजनम् पीताम्बरो जगन्नाथो जगत्राता जगत्पिता जगद्बन्धुर्जगत्स्रष्टा जगद्धाता जगन्निधिः जगदेकस्फुरद्वीर्यो नहम्वादी जगन्मयः सर्वाश्चर्यमयः सर्वसिद्धार्थः सर्वरञ्जितः सर्वामोघोद्यमो ब्रह्मरुद्राद्युत्कृष्टचेतनः शम्भोः पितामहो ब्रह्मपिता शक्राद्यधीश्वरः सर्वदेवप्रियः सर्वदेवमूर्तिरनुत्तमः सर्वदेवैकशरणं सर्वदेवैकदैवतम् यज्ञभुग्यज्ञफलदो यज्ञेशो यज्ञभावनः यज्ञत्राता यज्ञपुमान् बनमाली द्विजप्रियः द्विजैकमानदो विप्रकुलदेवोऽसुरान्तकः सर्वदुष्टान्तकृत्सर्वसज्जनानन्यपालकः सप्तलोकैकजठरः सप्तलोकैकमण्डनः सृष्टिस्थित्यन्तकृच्चक्री शार्ङ्गधन्वा गदाधरः शङ्खवृन्नन्दके पद्मपाणिर्गरुडवाहनः अनिर्देश्य वपुः सर्वपूज्यस्त्रैलोक्यपावनः अनन्तकीर्तिर्निस्सीमपौरुषः सर्वमङ्गलः सूर्यकोटिप्रतीकाशो यमकोटिदुरासदः मयकोटिजगत्स्रष्टा वायुकोटिमहाबलः कोटीन्दुजगदानन्दी शम्भुकोटिमहेश्वरः कन्दर्पकोटिलावण्यो दुर्गाकोट्यरिमर्दनः
समुद्रकोटिगम्भीरस्तीर्थकोटिसमाह्वयः कुबेरकोटिलक्ष्मीवान् शक्रकोटिविलासवान् हिमवत्कोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो यज्ञकोटिसमार्चनः सुधाकोटिस्वास्थ्यहेतुः कामधुक्कोटिकामदः ब्रह्मविद्याकोटिरूपः शिपिविष्टः शुचिश्रवाः विश्वम्भरस्तीर्थपादः पुण्यश्रवणकीर्तनः आदिदेवो जगज्जैत्रो मुकुन्दः कालनेमिः वैकुण्ठेश्वरमाहात्म्यो महायोगेश्वरोत्सवः नित्यतृप्तोऽलसद्भावो निःशङ्को नरकान्तकः दीनानाथैकशरणं विश्वैकव्यसनापहः जगत्कृपाक्षमो नित्यं कृपालुः सज्जनाश्रयः योगेश्वरः सदोदीर्णो वृद्धिक्षयविवर्जितः अधोक्षजो विश्वरेताः प्रजापतिशताधिपः शक्रब्रह्मार्चितपदः शम्भुर्ब्रह्मोर्ध्वधामगः सूर्यसोमेक्षणो विश्वभोक्ता सर्वस्य पारगः जगत्सेतुर्धर्मसेतुधरो विश्वधुरन्धरः निर्ममोऽखिललोकेशो निस्सङ्गोद्भुतभोगवान् वश्यमायो वश्यविश्वो विश्वक्सेनोऽसुरोत्तमः सर्वश्रेयः पतिर्दिव्यो नर्घ्यभूषणभूषितः सर्वलक्षणलक्षण्यः सर्वदैत्येन्द्रदर्पः समस्तदेव सर्वस्वं सर्वदैवतनायकः समस्तदेवकवचं सर्वदेवशिरोमणिः समस्तदेवतादुर्गः प्रपन्नाशनिपञ्जरः समस्तभयहृन्नामा भगवान् विष्टरश्रवाः विभुः सर्वहितोदर्को हतारिः स्वर्गतिप्रदः सर्वदैवतजीवेशो ब्राह्मणादिनियोजकः ब्रह्मशम्भुः शतार्धायुर्ब्रह्मज्येष्ठः शिशुः स्वराट् विराट् भक्तपराधीनः स्तुत्यः स्तोत्रार्थसाधकः परार्थकर्ता कृत्यज्ञः स्वार्थकृत्यसदोज्झितः सदानन्दः सदा भद्रः सदा शान्तः सदा शिवः सदा प्रियः सदा तुष्टः सदा पुष्टः सदार्चितः सदा पूतः पावनाग्र्यो वेदगुह्यो वृषाकपिः सहस्रनामा त्रियुगश्चतुर्मूर्तिश्चतुर्भुजः भूतभव्यभवन्नाथो महापुरुषपूर्वजः नारायणो
मञ्जुकेशः सर्वयोगविनिश्रितः वेदसारो यज्ञसारः सामसारस्तपोनिधि साध्यः श्रेष्ठः पुराणर्षिर्निष्ठा शान्तिः परायणम् शिवस्त्रिशूलविध्वंसी श्रीकण्ठैकवरप्रदः नरः कृष्णो हरिर्धर्मनन्दनो धर्मजीवनः आदिकर्ता सर्वसत्यः सर्वस्त्रीरत्नदर्पः त्रिकालजितकन्दर्प उर्वशी शृङ्मुनीश्वरः आद्यः कविर्हयग्रीवः सर्वभागीश्वरेश्वरः सर्वदेवमयो ब्रह्म गुरुर्भागीश्वरीपतिः अनन्तविद्याप्रभवो मूलाविद्याविनाशकः सर्वज्ञदो जगज्जाड्यनाशको मधुसूदनः अनन्तमन्त्रकोटीशः शब्दब्रह्मैकपारगः आदिविद्वान् वेदकर्ता वेदात्मा श्रुतिसागरः ब्रह्मार्थवेदहरणः सर्वविज्ञानजन्मभूः विद्याराजो ज्ञानमूर्तिर्ज्ञानसिन्धुरखण्डधीः मत्स्यदेवो महाशृङ्गो जगद्बीजबहित्रधृक् लीलाव्याप्ताखिलाम्भोधिश्चतुर्वेदप्रवर्तकः आदिकूर्मोऽखिलाधारस्तृणीकृत जगद्भरः अमरीकृत देवौघः पीयूषोत्पत्तिकारणम् आत्माधारो धराधारो यज्ञाङ्गो धरणीधरः हिरण्याक्षहरः पृथ्वीपतिः श्राद्धादिकल्पकः समस्तपितृभीतिघ्नः समस्तपितृजीवनम् हव्यकव्यैकभुक् हव्यकव्यैकफलदायकः रोमान्तर्लीनजलधी क्षोभिताशेषसागरः महावराहो यज्ञस्य ध्वंसको याज्ञिकाश्रयः श्रीनृसिंहो दिव्यसिंहः सर्वानिष्टार्थदुःखः एकवीरोद्भुतबलो यन्त्रमन्त्रैकभञ्जनः ब्रह्मादिदुस्सहज्योतिर्युगान्ताग्न्यतिभीषणः कोटिवज्राधिकनखो जगद्दुष्प्रेक्ष्यमूर्तिधृक् मातृचक्रप्रमथनो महामातृगणेश्वरः अचिन्त्यामोघवीर्याढ्यः समस्तासुरघस्मरः हिरण्यकशिपुच्छेदी कालः संकर्षिणीपतिः कृतान्तवाहनासह्यः समस्तभयनाशनः सर्वविघ्नान्तकः सर्वसिद्धिदः सर्वपूरकः समस्तपातकध्वंसी सिद्धमन्त्राधिकाह्वयः भैरवेशो हरार्तिघ्नः
कालकोटिदुरासदः दैत्यगर्भाश्राविनामा स्फुटद्ब्रह्माण्डगर्जितः स्मृतमात्राखिलत्राताद्भुतरूपो महाहरिः ब्रह्मचर्यशिरः पिण्डे दिक्पालोर्धाङ्गभूषणः द्वादशार्कशिरोदामा रुद्रशीर्षैकनूपुरः योगिनीग्रस्तगिरिजात्राता भैरवतर्जकः वीरचक्रेश्वरोऽत्युग्रोपमारिः कालशम्बरः क्रोधेश्वरो रुद्रचण्डी परिवारादिदुष्टभुक् सर्वाक्षोभ्यो मृत्युः कालमृत्युनिवर्तकः असाध्य सर्वदेवघ्नः सर्वदुर्ग्रह सौम्यकृत् गणेशकोटिदर्पघ्नो दुस्सहाशेषगोत्रः देवदानवदुर्दर्शो जगद्भयदभीषणः समस्तदुर्गतित्राता जगद्भक्षकभक्षकः उग्रशाम्बरमार्जारः कालमूषकभक्षकः अनन्तायुधदोर्दण्डी नृसिंहो वीरभद्रजित् योगिनी चक्रगुह्येशः शक्रारि पशुमांसभुक् रुद्रो नारायणो मेषरूपशङ्करवाहनः मेषरूपो शिवत्राता दुष्टशक्ति सहस्रभुक् तुलसीवल्लभो वीरो वामाचारोऽखिलेष्टदः महाशिवः शिवारूढो भैरवैककपालधृक् झिल्लीचक्रेश्वरः शक्रदिव्यमोहनरूपदः गौरी सौभाग्यदो माया निधिर्माया भयापः ब्रह्मतेजोमयो ब्रह्मश्रीमयश्च त्रयीमयः सुब्रह्मण्यो बलिध्वंसी वामनोदिति दुःखः उपेन्द्रो नृपतिर्विष्णुः कश्यपान्वयमण्डनः बलिस्वाराज्यदः सर्वदेवविप्रान्नदोच्युतः उरुक्रमस्तीर्थपादस्त्रिपदस्थस्त्रिविक्रमः व्योमपादः स्वपादाम्भः पवित्रितजगत्त्रयः ब्रह्मेशाद्यभिवन्द्याङ्घ्रिर्द्रुतधर्माङ्घ्रिधावनः द्रुतकर्माद्रिधरणः द्रुतधर्मा हि धावनः अचिन्त्याद्भुतविस्तारो विश्ववृक्षो महाबलः राहुमूर्धापराङ्गच्छिद् भृगुपत्नी शिरोहरः पापत्रस्तः सदा पुण्यो दैत्याशा नित्यखण्डनः पूरिताखिलदेवेशो विश्वार्थैकावतारकृत् स्वमाया नित्यगुप्तात्मा भक्तचिन्तामणिः सदा वरदः
कार्तवीर्यादिराजराज्यप्रदो नघः विश्वश्लाघ्योमिताचारो दत्तात्रेयो मुनीश्वरः पराशक्तिसदाश्लिष्टो योगानन्दः सदोन्मदः समस्तेन्द्रारितेजोहृत् परमामृतपद्मपः अनसूयागर्भरत्नम् भोगमोक्षसुखप्रदः जमदग्निकुलादित्यो रेणुकाद्भुतशक्तिकृत् मातृहत्यादिनिर्लेपः स्कन्दजिद् विप्रराज्यदः सर्वक्षत्रान्तकृद्वीरदर्पः कार्तवीर्यजित् सप्तद्वीपवती दाता शिवाचार्ययशःप्रदः भीमः परशुरामश्च शिवाचार्यैकविप्रभुक् शिवाखिलज्ञानकोशो भीष्माचार्योऽग्निदैवतः द्रोणाचार्यगुरुर्विश्वजैत्रधन्वा कृतान्तजित् अद्वितीयतपोमूर्तिर्ब्रह्मचर्यैकदक्षिणः मनुः श्रेष्ठः सतां सेतुर्महीयान् वृषभो विराट् आदिराजः क्षितिपिता सर्वरत्नैकदोहकृत् पृथुर्जन्माद्येकदक्षो गीः श्रीकीर्तिस्वयंवृतः जगद्वृत्तिप्रदश्चक्रवर्तिश्रेष्ठो द्वयास्त्रधृक् सनकादिमुनिप्राप्य भगवद्भक्तिवर्धनः वर्णाश्रमादिधर्माणां कर्ता वक्ता प्रवर्तकः सूर्यवंशध्वजो रामो राघवः सद्गुणार्णवः काकुत्स्थो वीरराड्राजा राजधर्मधुरन्धरः नित्यस्वस्थाश्रयः सर्वभद्रग्राही शुभैकदृक् नररत्नं रत्नगर्भो धर्माध्यक्षो महानिधिः सर्वश्रेष्ठाश्रयः सर्वशास्त्रार्थग्रामवीर्यवान् जगद्वशो दाशरथी सर्वरत्नाश्रयो नृपः समस्तधर्मसूः सर्वधर्मद्रष्टाखिलाघः अतीन्द्रो ज्ञानविज्ञानपारदश्च क्षमाम्बुधिः सर्वप्रकृष्टशिष्टेष्टो हर्षशोकाद्यनाकुलः पित्राज्ञात्यक्तसाम्राज्यः सपत्नोदयनिर्भयः गुहादेशार्पितैश्वर्यः शिवस्पर्धि जटाधरः चित्रकूटाप्तरत्नाद्रिर्जगदीशो वनेचरः यथेष्टामोघसर्वास्त्रो देवेन्द्रतनयाक्षिः ब्रह्मेन्द्रादिनतैषीको मारीचघ्नो विराधः ब्रह्मशापहताशेषदण्डकारण्यपावनः चतुर्दशसहस्रोग्ररक्षोघ्नैक
शरैकधृक् खरारिस्त्रिशिरो हन्ता दूषणघ्नो जनार्दनः जटायुषोऽग्निगतिदोऽगस्त्य सर्वस्वमन्त्रराट् लीलाधनुष्कोट्यापास्त दुन्दुभ्यस्थिमहाचयः सप्ततालव्यधाकृष्ट ध्वस्तपातालदानवः सुग्रीवराज्यदोहीनमनसैवाभयप्रदः हनुमद्रुद्रमुख्येश समस्तकपिदेहभृत् सनागदैत्यबाणैकव्याकुलीकृतसागरः सम्म्लेच्छकोटिबाणैकशुष्कनिर्दग्धसागरः समुद्राद्भुतपूर्वैकबद्धसेतुर्यशोनिधिः असाध्यसाधको लङ्कासमूलोत्कर्षदक्षिणः वरदृप्तजगच्छल्यपौलस्त्यकुलकृन्तनः रावणिघ्नः प्रहस्तश्चित् कुम्भकर्णभिदुग्रः रावणैकशिरश्चेत्ता निःशङ्केन्द्रैकराज्यदः स्वर्गास्वर्गत्वविच्छेदी देवेन्द्रारातिनिर्हरः रक्षो देवत्वहृद्धर्मा धर्मघ्नश्च पुरुष्टुतः नतिमात्रदशास्यारिर्दत्तराज्यविभीषणः सुधावृष्टिभृताशेषस्वसैन्योज्जीवनैककृत् देवब्राह्मणनामैकधाता सर्वामरार्चितः ब्रह्म सूर्येन्द्ररुद्रादि बृन्दार्पित सती प्रियः अयोध्याखिलराजन्यः सर्वभूतमनोहरः स्वामितुल्यकृपादण्डो हीनोत्कृष्टैकसत्प्रियः स्वपक्षादिन्यायदर्शी हीनार्थाधिकसाधकः व्याधव्याजानुचितकृत्तारकोऽखिलतुल्यकृत् पार्वत्याधिकयुक्तात्मा प्रिया त्यक्तः स्मरारिजित् साक्षात् कुशलवच्छद्मेन्द्रादितातोपराजितः कोशलेन्द्रो वीरबाहुः सत्यार्थत्यक्तसोदरः शरसन्धाननिर्धूतधरणीमण्डलोदयः ब्रह्मादिकाम्यसान्निध्यसनाथीकृत दैवतः ब्रह्मलोकाप्तचाण्डालाद्यशेषप्राणिसार्थकः स्वर्णीतगर्धवाश्वादिश्चिरायोध्यावनैककृत् रामो द्वितीयसौमित्रिर्लक्ष्मणः प्रहतेन्द्रजित् विष्णुभक्त्याप्तरामाङ्घ्रिः पादुकाराज्यनिर्वृतः भरतोऽसह्यगन्धर्वकोटिघ्नो लवणान्तकः शत्रुघ्नो वैद्यराजायुर्वेदगर्भौषधीपतिः नित्यामृतकरो धन्वन्तरिर्यज्ञो जगद्धरः सूर्यारिघ्नः
सुराजीवो दक्षिणेशो द्विजप्रियः छिन्नमूर्धोपदेशार्कः शेषाङ्गस्थापितामरः विश्वार्थाशेषकृतराहु शिरश्छेदाक्षताकृतिः वाजपेयादिनामाग्निर्वेदधर्मपरायणः श्वेतद्वीपपतिः सांख्यप्रणेता सर्वसिद्धिराट् विश्वप्रकाशितज्ञानयोगो मोहतमिश्रः देवहूत्यात्मजः सिद्धः कपिलः कर्दमात्मजः योगस्वामी ध्यानभङ्गसगरात्मज भस्मकृत् धर्मो वृषेन्द्रः सुरभीपतिः शुद्धात्मभावितः शम्भुस्त्रिपुरदाहैकस्थैर्यविश्वरथोद्वहः भक्तशम्भुजितो दैत्यामृतबापी समस्तपः महाप्रलयविश्वैको द्वितीयोऽखिल नागराट् शेषदेवः सहस्राक्षः सहस्रास्य शिरोभुजः फणामणिकणाकारयोजिताब्ध्यम्बुदक्षितिः कालाग्निरुद्रजनको मुसलास्त्रो हलायुधः नीलाम्बरो वारुणीशो मनोवाक्कायदोषः असन्तोषो दृष्टिमात्रपातितैकदशाननः बलिसंयमनो घोरो रोहिणेयः प्रलम्बः मुष्टिकघ्नो द्विविधः कालिन्दीकर्षणो बलः रेवतीरमणः पूर्वभक्तिखेदाच्युताग्रजः देवकी वसुदेवाौह कश्यपादितिनन्दनः वार्ष्णेयः सात्वतां श्रेष्ठः शौरिर्यदुकुलोद्वहः नराकृतिः परं ब्रह्म सव्यसाचिवरप्रदः ब्रह्मादिकाम्यलालित्य जगदाश्चर्यशैशवः पूतनाघ्नः शकटभिद् यमलार्जुनभञ्जनः बातासुरारिः केशिघ्नो धेनुकारिर्गवीश्वरः दामोदरो गोपदेवो यशोदानन्ददायकः कालीयमर्दनः सर्वगोपगोपीजनप्रियः लीला गोवर्धनधरो गोविन्दो गोकुलोत्सवः अरिष्टमथनः कामोन्मत्तगोपी विमुक्तिदः सद्यः कुवलया पीडघाती चाणूरमर्दनः कंसारिरुग्रसेनादिराज्यव्यापारितापरः सुधर्माङ्कितभूर्लोको जरासन्ध बलान्तकः त्यक्तभग्नजरासन्धो भीमसेन यशः प्रदः सान्दीपनिमृतापत्यदाता
सर्वभूपतिकोटिजित् रुक्मिणीरमणो रुक्मिशासनो नरकान्तकः समस्तसुन्दरीकान्तो मुरारिर्गरुडध्वजः एकाकिजितरुद्रार्क मरुदाद्यखिलेश्वरः देवेन्द्रदर्पः कल्पद्रुमालङ्कृत भूतलः बाणबाहुसहस्रच्छित् नन्द्यादिगणकोटिजित् लीलाजितमहादेवो महादेवैकपूजितः इन्द्रार्थार्जुननिर्भङ्गजयदः पाण्डवैकधृक् काशीराजशिरश्चेत्ता रुद्रशक्त्येकमर्दनः विश्वेश्वरप्रसादाक्षः काशीराजसुतार्दनः शम्भुप्रतिज्ञाविध्वंसी काशी निर्दग्धनायकः काशीशगणकोटिघ्नो लोकशिक्षा शिवार्चकः युवतीव्रतयो वश्यः पुरा शिववरप्रदः शङ्करैकप्रतिष्ठाधृक् स्वांशशङ्करपूजकः शिवकन्याव्रतपतिः कृष्णरूप शिवारिहा महालक्ष्मी वपुर्गौरी त्राता वैदलवृत्रः स्वधाम मुचुकुन्दैकनिष्कालयवनेष्टकृत् यमुनापतिरानीतपरिलीन शिवात्मजः श्रीदामरङ्कभक्तार्थ भूम्यानीतेन्द्रवैभवः दुर्वृत्तशिशुपालैक मुक्तिकोद्धारकेश्वरः आचाण्डालादिकप्राप्य द्वारकानिधिकोटिकृत् अक्रूरोद्धवमुख्यैक भक्तस्वच्छन्दमुक्तिदः सबालस्त्रीजलक्रीडोऽमृतबापीकृतार्णवः ब्रह्मास्त्रदग्धगर्भस्थ परीक्षिज्जीवनैककृत् परिलीन द्विजसुता नेतार्जुनमदापहः गूढमुद्राकृतिग्रस्त भीष्माद्यखिलगौरवः पार्थार्थखण्डिताशेषदिव्यास्त्रः पार्थमोहकृत् गर्भशापच्छलध्वस्त यादवोर्बीभयापहः जराव्याधारिगतिदः स्मृतिमात्राखिलेष्टदः कामदेवो रतिपतिर्मन्मथः शम्बरान्तकः अनङ्गोजितगौरीशो रतिकान्तः सदेप्सितः पुष्पेशुर्विश्वविजयी स्मरः कामेश्वरी प्रियः उषापतिर्विश्वकेतुर्विश्वतृप्तोऽधिपूरुषः चतुरात्मा चतुर्व्यूहश्चतुर्युग विधायकः चतुर्वेदैकविश्वात्मा सर्वोत्कृष्टांशकोटिकः आश्रमात्मा पुराणर्षिर्व्यासः शाखा सहस्रकृत्
महाभारत निर्माता कवीन्द्रो वादरायणः कृष्णद्वैपायनः सर्वपुरुषार्थैकबोधकः वेदान्तकर्ता ब्रह्मैकव्यञ्जकः पुरुवंशकृत् बुद्धो ध्यानजिताशेषदेवदेवो जगत्प्रियः निरायुधो जगज्जैत्रः श्रीधरो दुष्टमोहनः दैत्यवेदबहिष्कर्ता वेदार्थश्रुतिगोपकः शौद्धोदनिर्दृष्टदिष्टः सुखदः सदसस्पतिः यथा योग्याखिलकृपः सर्वशून्योऽखिलेष्टदः चतुष्कोटिपृथक्तत्त्वं प्रज्ञापारमितेश्वरः पाखण्डवेदमार्गेशः पाखण्डश्रुतिगोपकः कल्की विष्णुयशः पुत्रः कलिकालविलोपकः समस्तम्लेच्छदुष्टघ्नः सर्वशिष्टद्विजातिकृत् सत्यप्रवर्तको देवद्विजदीर्घक्षुधापहः अश्वबारादिरेवान्तः पृथ्वीदुर्गतिनाशनः सद्यः क्ष्मानन्तलक्ष्मीकृत् नष्टनिःशेषधर्मवित् अनन्तस्वर्णयागैक हेमपूर्णाखिलद्विजः असाध्यैकजगच्छास्ता विश्ववन्द्यो जयध्वजः आत्मतत्त्वाधिपः कर्तृश्रेष्ठो विधिरुमापतिः भर्तृश्रेष्ठः प्रजेशाग्र्यो मरीचिर्जनकाग्रणीः कश्यपो देवराजेन्द्रः प्रह्लादो दैत्यराट् शशी नक्षत्रेशो रविस्तेजः श्रेष्ठः शुक्रः कवीश्वरः महर्षिराड् भृगुर्विष्णुरादित्येशो बलिः स्वराट् वायुर्बह्निः शुचिश्रेष्ठः शङ्करो रुद्रराड् गुरुः विद्वत्तमश्चित्ररथो गन्धर्वाग्र्योऽक्षरोत्तमः वर्णादिरग्र्यः स्त्रीगौरी शक्त्याग्र्या श्रीश्च नारदः देवर्षिराट् पाण्डवाग्र्योऽर्जुनो बादप्रबादराट् पवनः पवनेशानो वरुणो यादसाम्पतिः गङ्गातीर्थोत्तमोद्यूतं छत्रकाग्र्यम्बरौषधम् अन्नं सुदर्शनोऽस्त्र्याग्र्यं वज्रं प्रहरणोत्तमम् उच्चैः श्रवावाजिराजः ऐरावत इवेश्वरः अरुन्धत्येकपत्नीशो यश्वत्थोशेषवृक्षराट् अध्यात्मविद्या विद्याग्र्यः
प्रणवश्छन्दसाम्बरः मेरुर्गिरिपतिर्मार्गो मासाग्र्यः कालसत्तमः दिनाद्यात्मा पूर्वसिद्धः कपिलः सामवेदराट् तार्क्ष्यः खगेन्द्रो ऋत्वग्र्यो वसन्तः कल्पपादपः दातृश्रेष्ठः कामधेनुरार्तिघ्नाग्र्यः सुहृत्तमः चिन्तामणिर्गुरुश्रेष्ठो माता हिततमः पिता सिंहो मृगेन्द्रो नागेन्द्रो वासुकिर्नृवरो नृपः वर्णेशो ब्राह्मणश्चेतः कर्णाग्र्यो नमो नमः इत्येतद्वासुदेवस्य विष्णोर्नाम सहस्रकम् सर्वापराधशमनं परं भक्तिविवर्धनम् अक्षयब्रह्मलोकादिसर्वार्थाप्येकसाधनम् विष्णुलोकैकसोपानं सर्वदुःखविनाशनम् समस्तसुखदं सद्यः परनिर्वाणदायकम् कामक्रोधादिनिःशेषमनोमलविशोधनम् शान्तिदं पावनं नृणां महापातकिनामपि सर्वेषां प्राणिनामाशु सर्वाभीष्टफलप्रदम् समस्तविघ्नशमनं सर्वारिष्टविनाशनं घोरदुःखप्रशमनं तीव्रदारिद्र्यनाशनम् ऋणत्रयापहं गुह्यं धनधान्ययशस्करम् सर्वैश्वर्यप्रदं सर्वसिद्धिदं सर्वधर्मदम् तीर्थयज्ञतपोदानव्रतकोटिफलप्रदं जगज्जाड्यप्रशमनं सर्वविद्याप्रवर्तकम् राज्यदं भ्रष्टराज्यानां रोगिणां सर्वरोगहृत् बन्ध्यानां सुतदं चायुः क्षीणानां जीवितप्रदम् भूतग्रहविषध्वंसि ग्रहपीडाविनाशनं माङ्गल्यं पुण्यमायुष्यं श्रवणात् पठनाज्जपात् सकृदस्याखिला वेदाः साङ्गामन्त्राश्च कोटिशः पुराणशास्त्रस्मृतयः श्रुताः स्युः पठितास्तथा जप्त्वास्यैकाक्षरं श्लोकं पादं वा पठति प्रिये नित्यं सिद्ध्यति सर्वेष्टमचिरात् किमुताखिलम् नानेन सदृशं सद्यः प्रत्ययं सर्वकर्मसु इदं भद्रे त्वया गोप्यं पाठ्यं स्वार्थैकसिद्धये नावैष्णवाय दातव्यं विकल्पोपहतात्मने भक्तिश्रद्धाविहीनाय विष्णुसामान्यदर्शिने देयं पुत्राय शिष्याय सुहृदे हितकाम्यया
मत्प्रसादादतो नेदं ग्रहीष्यन्त्यल्पमेधसः कलौ सद्यः फलं कल्पग्रामं नेष्यति नारदः लोकानां भाग्यहीनानां येन दुःखं विनश्यति द्वित्रेषु वैष्णवेष्वेतदार्यावर्ते भविष्यति नास्ति विष्णोः परं धाम नास्ति विष्णोः परं तपः नास्ति विष्णोः परो धर्मो नास्ति मन्त्रो ह्यवैष्णवः नास्ति विष्णोः परं ध्यानं नास्ति विष्णोः परा गतिः सर्वतीर्थमयो विष्णुः सर्वशास्त्रमयः प्रभुः सर्वक्रतुमयो विष्णुः सत्यं सत्यं वदाम्यहम् पार्वत्युवाच धन्यास्म्यनुग्रहीतास्मि कृतार्थास्मि जगत्पते यन्मयेदं श्रुतं स्तोत्रं त्वद्रहस्यं सुदुर्लभं कामाद्यासक्तचित्तत्वात् किं तु सर्वेश्वर प्रभो त्वन्मयत्वात् प्रमादाद्वा शक्नोमि पठितुं न चेत् विष्णोः सहस्रनामैतत् प्रत्यहं वृषभध्वज नाम्नैकेन तु येन स्यात् तत्फलं ब्रूहि मे प्रभो महादेव उवाच राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्री पद्मपुराणे उत्तरखण्डे पार्वती शिव संवादे श्री विष्णोर्नाम सहस्रं च वासुदेव सहस्रनाम स्तोत्रम् संपूर्णम्।